Hey Krishna everyone, my name is Revedan. Today I am going to recite chapter 12. Om Sri Paramatmane Namaha Sriman Bhagavad Gita Atadvadashodhyaya Bhakti Yogaha अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमौ व्यक्तं तेषां के योगवित्तमाः श्री भगवानुवाच मय्यावेश्यमनो ये मां नित्ययुक् उपासते श्रद्धया परयोपेता ते मे युक्ततमामताः ते त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्तमचलं ध्रुवम् तन्नियम्येन्द्रियज्ञामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सत्तचेतसाम् अव्यक्ता हि गते दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते ते चामहं समुद्धर्ता मृत्युतं सारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवेशय इव शिक्ष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादासं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिताः सर्वकर्मफलत्यागी ततः कुर्यतात्मवान् श्रेयो ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तसमे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षशुचिर्दक्षो उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःख
तेषु तमसङ्गति वर्जितः तुल्य निन्दात् स्तुतेर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्य रमते भक्तिमान्ये प्रियो नरः हेतु धर्म्या कृतमिदं यथोक्तं पर्युपासते श्रद्धदानामत्परवा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु। धन्यवादः। हरे कृष्ण।